एकपञ्चाशत् सर्गः धूम्राक्षाभिषेणनम् तेषां सुदुमुलं शब्दं वानराणां तरस्विनां नर्दतां राक्षसैः सार्धं तदा शुश्राव रावणः स्निग्धगम्भीरनिर्घोषं श्रुत्वा स निनदं भृशं सचिवानां ततस्तेषां मध्ये वचनमब्रवीत् यथासौ सम्प्रकृष्टानां वानराणां समुत्थितः बहूनां सुमहान्नादः मेघानामिव गर्जतां व्यक्तं सुमहती प्रीतिः एतेषां नात्र संशयः तथा हि विपुलैर्नादैः चुक्षुभे वरुणालयः तौ तु बद्धौ शरैस्तीक्ष्णैः भ्रातरौ रामलक्ष्मणौ अयं च सुमहान्नादः शङ्खां जनयतीव मे एतत्तु वचनं चोक्त्वा मन्त्रिणो राक्षसेश्वरः उवाच नैवृतांस्तत्र समीपपरिवर्तिनः ज्ञायतां तूर्णमेतेषां सर्वेषां वनचारिणां शोककाले समुत्पन्ने हर्षकारणमुत्थितम् तथोक्थास्तेन सम्भ्रान्ताः प्राकारमधिरुह्यते ददृशु पालितां सेनां सुग्रीवेण महात्मना तौ च मुक्तौ सुघोरेण शरबन्धेन राघवौ समुत्थितौ महावेगौ विषेदु प्रेक्ष्य राक्षसाः सन्त्रस्तहृदया सर्वे प्राकारादवरुह्यते विषण्णवदनाघोराः राक्षसेन्द्रमुपस्थिताः तदप्रियं दीनमुखाः रावणस्य निशाचराः कृत्स्नं निवेदयामासुः यथावद्वाक्यकोविदाः यौताविन्द्रजिता युद्धे भ्रातरौ रामलक्ष्मणौ निबद्धौ शरबन्धेन निष्प्रकम्पभुजौ कृतौ विमुक्तौ शरबन्धेन तौ दृश्येते रणाजिरे पाशानिव गजौ छित्त्वा गजेन्द्रसमविक्रमौ तच्छ्रुत्वा वचनं तेषां राक्षसेन्द्रो महाबलः चिन्ताशोकसमाक्रान्तः विषण्णवदनोऽब्रवीत् घोरैर्दत्तवरैर्बद्धौ शरैराशीविशोपमैः अमोघैः सूर्यसङ्काशैः प्रमथ्येन्द्रजितायुधि तदस्त्रबन्धमासाध्य यदि मुक्तौ रिपु मम संशयस्थमिदं सर्वम् अनुपश्याम्यहं बलम् निष्फला खलु संवृत्ताः शरावासुकि तेजसः आदत्तं यैस्तु सङ्ग्रामे रिपूणां मम जीवितम् एवमुक्त्वा तु संक्रुद्धः निःश्वसन्नुरगो यथा अब्रवीद्रक्षसां मध्ये धूम्राक्षं नाम राक्षसं बलेन महता युक्तः रक्षसां भीमविक्रम त्वं वधायाभिनिर्याहि रामस्य सह वानरैः एवमुक्तस्तु धूम्राक्षः राक्षसेन्द्रेण धीमता कृत्वा प्रणामं संहृष्टः निर्जगामनृपालयात् अभिनिष्क्रम्य तद्द्वारं बलाध्यक्षमुवाचः त्वरयस्व बलं तूर्णं किं चिरेण युयुत्सतः धूम्राक्षवचनं श्रुत्वा बलाध्यक्षो बलानुगः बलमुद्योजयामास रावणस्याज्ञया धृतं ते बद्धघण्टाबलिनः घोररूपा निशाचराः विगर्जमाना संहृष्टाः धूम्राक्षं पर्यवारयन् विविधायुधहस्ताश्च शूलमुद्गरपाणयः गदाभिः पट्टसैर्दण्डैः आयसैर्मुसलैर्भृशं परिघैर्भिण्डिपालैश्च भल्लैः प्रासैः परश्वधैः निर्ययू राक्षसादिभ्यः नर्दन्तो जलदायथा
रथैकवचिनस्त्वन्ये ध्वजैश्च समलङ्कृतैः सुवर्णजालविहितैः खरैश्च विविधाननैः हयैः परमशीघ्रैश्च गजेन्द्रैश्च मदोत्कटैः निर्ययो राक्षसव्याघ्राः व्याघ्रा इव दुरासदाः वृकसिंहमुखैर्युक्तम् खरैकनकभूषणैः आरुरोहरथं दिव्यं धूम्राक्षखरनिःस्वनः स निर्यातो महावीर्यः धूम्राक्षो राक्षसैर्वृतः प्रहसन् पश्चिमद्वारं हनूमान् यत्र यूथपः रथप्रवरमास्थाय खरयुक्तं खरस्वनम् प्रयान्तं तु महाघोरं राक्षसं भीमविक्रमम् अन्तरिक्षगता घोराः शकुना प्रत्यवारयन् रथशीर्षे महान् भीमः गृध्रश्च निपपातः ध्वजाग्रे ग्रथिताश्चैव निपेतुः कुणपाशनाः रुधिराद्रो महान् श्वेतः कबन्धपतितो भुवि विस्वरं चोत्सृजन्नादं धूम्राक्षस्य समीपतः पवर्ष रुधिरं देवः सञ्चचाल च मेदिनी प्रतिलोमं ववौ वायुः निर्घातसमनिःस्वनः तिमिरौघावृतास्तत्र दिशश्च न च काशिरे सतूत्पातांस्तदा दृष्ट्वा राक्षसानां भयावहान् प्रादुर्भूतान् सुघोरांश्च धूम्राक्षो व्यथितो भवत् मुमुहुः राक्षसा सर्वे धूम्राक्षस्य पुरःसराः ततः सुभीमो बहुभिर्निशाचरैः मृतोऽभिनिष्क्रम्य रणोत्सुको बली ददर्शतां राघवबाहुपालितां महौघकल्पां बहुवानरीं च इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां युद्धकाण्डे धूम्राक्षाभिषेणनं नाम एकपञ्चाशत् सर्गः।